व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि उपसर्गाद्रिति धातु इति सूत्रस्य व्याख्यानं चलति। पूर्वदिने एतस्मिन् सूत्रे धातुग्रहणस्य किं फलम् इत्येतद्विषये विचारः सञ्जातः। तस्मिन्नेव विचारप्रसङ्गे अत्र विचारः चलति यत् तुगागमः यत्र प्राप्नोति तत्र यथा अग्नेच्छत्रमित्यादौ अत्र एतस्मिन् स्थले किं भवति यत् वाक्यसंस्कारपक्षे अत्र अग्निस छत्रस इत्यवस्थायाम् अत्र संबोधने संबुद्धिगुणे ह्रस्वस्य गुणः इति सूत्रेण गुणे सति अग्ने सा वायु स इत्यत्र संबुद्धिलोपस्यापि प्राप्तिः वर्तते, संबुद्धिगुणस्यापि प्राप्तिः वर्तते अग्निसा छत्रसा इत्यवस्थायाम् एवं वायुसा छत्रसा इत्यवस्थायां तत्र तुगागमो वा भवतु संबुद्धिलोपो संबुद्धिगुणो वा भवतु इति तत्र प्रश्नः आगतः। तद्विषये अत्र तत्र भाष्यकारः समाहितवान् यत् संबुद्धिगुणः भवति विप्रतिषेधेन एवं रूपेण तस्मिन् विषये पुनः प्रश्नः भवति स तर्हि विप्रतिषेधो वक्तव्यः। तदा पुनः अपि समाधानं कृतम् आसीत् न वा बहिरङ्गलक्षणत्वात्, अर्थात् तत्र विप्रतिषेधः न वक्तव्यः यतो हि अत्र तुक् बहिरङ्गः भवति, गुण अन्तरङ्गः भवति, अतः सिद्धं बहिरङ्गम् अन्तरङ्गे इति रीत्या गुणस्य कर्तव्ये बहिरङ्गस्य तुकः असिद्धत्वात् तुगागमः अत्र पूर्वं न भवति। फलतः गुणे अङ्ग्यादिलोपे अनन्तरम् अग्ने छत्र इत्यवस्थत्रम् इत्यवस्थायां तुगागमे पदान्तवा इति सूत्रेण अग्नेच्छत्रं वायोच्छत्रम् इति रूपद्वयं सिद्ध्यति। एवं रूपेण तत्र समाधानं कृतमासीत्। अद्य अग्रे वार्ता वर्तते यत् एकत्र तुगागमः प्राप्तः भवति, एकत्र अन्ये विधयः प्राप्तः भवन्ति। तत्र तुगागमो भवतु अन्ये विधयो वा भवन्तु किम् अत्र करणीयम् इति विषये अत्र वार्तिककारः वार्तिकं प्रस्तौति। सम्प्रसारण दीर्घत्व ण्यल्लोपाभ्यास गुणादयश्च इति वार्तिकं वर्तते। अर्थात् सम्प्रसारण विधानं, दीर्घ विधानं एवमेव अत्र णिलोप अल्लोप विधानम्, णिलोप विधानम् अल्लोप विधानम्, अभ्यास गुण विधानम् एवं अत्र
सर्वान् एते सर्वे तुगागमं विप्रतिषेधेन प्रबाध्य भवन्ति इति एतस्य वार्तिकस्य आशयः। संप्रसारण दीर्घत्व ण्यल्लोपाभ्यास गुणादयश्च तुकः भवन्ति विप्रषेधन, अर्थात तुकः विप्रषेधेन प्रबाध्य भवन्ति इत्यर्थः। एतेषां कुत्र एवं भूतं स्वरूपं वर्तते यत्र एतादृशी स्थिति वर्तते एतस्य उच्यते यदा संप्रसारण दीर्घस्य अवकाशः, संप्रसारण दीर्घत्व, तो संप्रसारण दीर्घस्य अवकाशः भवति हूतः जीनः संवीतः शूनः। अत्र हूतः अत्र ह्वेय धातुः अक्ता प्रत्ययः, अत्र ह्वेय घटकस्य वकार संप्रसारणे दीर्घे च कृते सति हूतः इति भवति। एवं ज्या वयो हानुः इति धातुः तस्मादपि उक्ता प्रत्ययः। अत्रापि ज्या घटकस्य यकारस्य अत्र संप्रसारणे दीर्घे ज्या परस्य निष्ठा तकारस्य नकारे जीनः इति रूपं भवति। एवं संपूर्वक वेय धातुः वर्तते। ततः अत्रापि वकारस्य तत्र व्ये इत्यत्र यकारस्य संप्रसारणे सति दीर्घे च कृते संवीतः भवति। एवं अत्र श्वी इति धातुः वर्तते। तस्मात् अत्रक्ता प्रत्ययः अत्र श्वी घटकस्य वकारस्य अत्र संप्रसारणे पूर्वरूपे दीर्घे निष्ठा तकारस्य नकारे च कृते शूनः इति भवति। तो संप्रसारण दीर्घत्वस्य अत्र अवकाशः हूतः जीनः संवीतः शूनः इत्यत्र वर्तते। तुकः अवकाशः कुत्र वर्तते? यथा अग्निचित् सोमसुत्, अग्निं चिनोति सोमं सुनोति इति विग्रहे अत्र क्युप्च इति सूत्रेण क्युपि सर्वापहार लोपे पित्वा तत्र ह्रस्वस्य पित् कृते तुक् इति सूत्रेण तुगागमे कृते सति अग्निचित् सोमसुत् इति वर्तते। अत्र परिवीषु शकहूषु अत्र किं भवति? अत्र उभयोः प्राप्तिर्भवति। अत्र संप्रसारण दीर्घस्यापि प्राप्तिर्भवति, अथ च अत्र तुगागमस्यापि प्राप्तिर्भवति। अत्रापि वेय धातुः ह्वेय धातुः इति वर्तते। अत्र यदा संप्रसारणस्य दीर्घः प्राप्नोति अथ च अत्र तुगागमः प्राप्नोति। ह्रस्वस्य पिति कृते तुक् इति सूत्रेण तुगागमोऽपि अत्र प्राप्नोति। तर्हि अत्र किं स्यात्? अत्र तत्र तुगागमस्य प्राप्ति कथं भवति? तत्र कारणम् एवमस्ति, अत्र परिपूर्वक यः वेय धातुः शकपूर्वक यः होय धातुः अत्र क्युप् प्रत्ययः अत्र वर्तते। तदैव संप्रसारणं पूर्वरूप तत्र संप्रसारण पूर्वरूप एकादेशस्य भवति। अनन्तरम् अत्र दीर्घोऽपि प्राप्नोति हलः इति सूत्रेण। ह्रस्वस्य पित् कृते तुगागमो प्राप्नोति। अत्र तुगागमः भवति दीर्घो वा भवति इति विचारणायाम् अत्र विप्रतिषेधेन तुगागमं प्रबाध्य अत्र संप्रसारण कार्यं भवति, संप्रसारण दीर्घः भवति। अनन्तरं ह्रस्वाभावात् तुगागमाभावः तेन हूतः तत्तेन परिवीषु शकहूषु इत्येवमेव रूपं सिद्ध्यति। अतः तत्र दोषः न जायते। एवं णिल्लोप विषयेपि णिलोपस्य अवकाशः कारणहारणः। अत्र ण्यन्तकारी धातुः भवति। अत्र ण्यासस्रन्थो युच् इति सूत्रेण यदा युच् प्रत्ययः भवति, युचः युकारस्य अनादेशे स्त्रियां विक्तिन् इति विषये अत्र युच् प्रत्ययस्य कथितत्वात् अत्र स्त्रीत्वे अत्र टाबादिकारे कृते सति अत्र पूर्वम् अत्र तत्र णिलोपस्य प्राप्तिर्भवति।
णिलोप विधायकम् अत्र णेर् अनिट् इति सूत्रं वर्तते, तेन णिक् लोपस्य प्राप्तिः अत्र भवति। अथ च तुगागमस्य विषयः स एव अग्निचित् सोमसुत् इति वर्तते, तत्र तुगागमः चरितार्थः वर्तते। अत्र प्रकार्यगतः प्रहार्यगतः अत्र उभयस्य प्राप्तिः वर्तते, अर्थात् अत्र तुगागमस्य प्राप्तिः वर्तते, अथ च णिलोपस्य प्राप्तिः वर्तते। अत्र तुगागमस्य प्राप्तिः केन सूत्रेण वर्तते, अथ च अत्र णिलोपस्य प्राप्तिः केन सूत्रेण वर्तते इति प्रश्नः जायते। तत्र णिलोपस्य प्राप्ति विधायकं सूत्रं तदेव णेर् अनिट् इति सूत्रं। तुग्विधायकम् अत्र शास्त्रं वर्तते, यतो हि अत्र ल्यप् भवति, अतः अत्र तुगागमस्य प्राप्तिः अस्य ह्रस्वत् तुक् इति सूत्रेण एव अत्र भवति। यतो हि तुगागमस्य प्राप्तिः कदा स्यात्, प्रकारी, यतो हि तत्र स्वरूपम् एवं वर्तते, कारयित्वा, अत्र कारयित्वा इति अत्र त्वा प्रत्ययकृते स्थिति, कारयित्वा हारयित्वा इति रूपं भवति। यदा प्र इति शब्देन समासः क्रियते तदा प्रकारित्व प्रहारित्व इत्यवस्थायाम् अत्र ल्यप् प्रत्ययः भवति, तेन प्रकारी य प्रहारी य इत्यवस्था जायते। अत्र ल्यपः पित्वात् अत्र ह्रस्वस्य पित् कृत्तुक् इति सूत्रेण तुगागमस्य प्राप्तिः भवति। एवं च णेर् अनिट् इति सूत्रेण णेर् लोपः प्राप्तिः भवति। अतः अत्र विप्रतिषेधे परं कार्यम् इति रीत्या अत्र परत्वात् णिलोपः तुगागमं प्रबाध्य प्रवर्तते, तेन णेर् लोपे कृते सति ह्रस्वाभावात् अत्र तुगागमः न भवति, तेन प्रकार्यगतः प्रहार्यगतः इति रूपं जायते। एवं अल्लोपस्य अवकाशः प्रचिकीर्षिता प्रजिहीर्षिता इति। कथम् एतत् रूपं वर्तते, अत्र प्रपूर्वक सनन्त चिकीर्ष धातुः जिहीर्ष धातुः, तस्मात् तत्र त्रिच् प्रत्ययः अडवुल् त्रिच इति सूत्रेण त्रिच् प्रत्ययः भवति। तेन प्रचिकीर्ष त्रिच्, त्रिच् इत्यत्र त्रि अवशिष्यते, तो प्रचिकीर्षत्रि प्रजिहीर्षति इति वर्तते। अत्र किं भवति, अत्र तत्र त्रिच् प्रत्यये त्रिचः आर्धातुक संज्ञा भवति, अर्धातुकं शेष इति सूत्रेण, अर्धातुकस्य बलादि इति सूत्रेण इडागमः भवति। तेन प्रचिकीर्ष इत्रि प्रजिहीर्ष इत्रि इत्यवस्थायाम् अत्र अकारस्य लोपे, तो लोपः इति सूत्रेण अकारस्य लोपे वर्णसम्मेलने स्वादिकारे च कृते सति प्रचिकीर्षिता प्रजिहीर्षिता इति भवति। अत्र अल्लोपः चरितार्थतः। तुकः विषयः अग्निचित् सोमसुत् इति तत्र वर्तते, तुकः स एव। इह उभयं प्राप्नोति, प्रचिकीर्ष्य गतः प्रजिहीर्ष्य गतः। अत्र किम् अस्ति, प्रचिकीर्ष प्रजिहीर्ष इति प्रपूर्वक चिकीर्ष धातुः प्रपूर्वक जिहीर्ष धातुः। अत्र त्वा प्रत्ययः प्रजिहीर्षत्वा प्रहीर्ष प्रचिकीर्षः प्रचिकीर्षत्वा प्रजिहीर्षत्वा इति भवति। अत्र ल्यपि सति अनुबन्धलोपे प्रचिकीर्षया प्रजिहीर्षया। अत्र तो लोपः सूत्रेण अकारस्य प्राप्तिः भवति। अथ च ह्रस्वस्य पिति कीर्ति तुक् इति सूत्रेण तुगागमस्य प्राप्तिर्भवति। अत्रापि तुगागमम् अत्र परत्वात् प्रबाध्य अत्र अल्लोपे सति प्रचिकीर्ष प्रजिहीर्ष इति रूपं सिद्ध्यति। एवं अभ्यास गुणादयश्च तुकः भवन्ति विप्रतिषेधेन इत्यपि वर्तते। अभ्यास गुणादयः अतिपदेन अन्यानि यानि कार्याणि तान्यपि
गृह्यन्ते इति कृत्वा अभ्यासगुणादेशस्य इति आदिपदमत्र दत्तं वर्तते। तो अभ्यासगुणादेशस्य तत्र भवन्ति तुकाः परत्वात् प्रबाधे विप्रतिषेधेन। प्रश्नः भवति भवन्तः अत्र अभ्यासगुणादयश्च इति वदन्ति, तर्हि आदिपदेन केषां केषां ग्रहणं भवति? एवं तु नास्ति ये केचन सन्ति समेषामपि ग्रहणं भवतु नाम। तर्हि के सन्ति येषाम् आदिपदेन ग्रहणं भवति? तदत्र भाष्यकारः कथयति अत्र आदिपदेन ह्रस्वत्व अत्व इत्व गुणाः, ह्रस्वत्वस्य अत्वस्य इत्वस्य गुणस्य च तत्र प्राप्ति भवति, ते तुकं विप्रतिषेधेन प्रबाध्य भवन्ति इत्यर्थः। एतेषां समेषां पृथक् पृथक् उदाहरणानि अत्र दर्शितानि सन्ति। यथा ह्रस्वत्वस्य अवकाशः भवति ययतुः ययुः तस्ततुः तस्तुः। कथम्? अत्र या प्रापणे धातुः स्थागतिनिवृत्तौ धातुः, एताभ्यां धातुभ्याम् अत्र लिट् लकारः अत्र प्रथमपुरुष द्विवचने तस् प्रत्यय, बहुवचने झि प्रत्ययः। अत्र प्रसंपदानां तत्र लिटः प्रसंपदालमाः इत्यनेन अत्र तस् इत्यस्थाने अतुस् इति, झि स्थाने उस् इति आदेशः भवति। या अतुस् या उस्, स्था अतुस् स्था उस् एवं व्यवस्था वर्तते। अत्र द्वित्वाभ्यासादि कार्ये कृते सति अत्र या अतुस् या उस् एवमेव अत्र तत्र त स्था तत्र अत्र किं भवति? था तत्र सर्वपूर्वः खया शिष्यते इति थ इत्यस्य अवशेषः भवति। तो था स्था अतुस् थ स्था उष् इति भवति। अत्र थकारस्य चर्त्वे अत्र तकारः भवति। अत्र ह्रस्वः अपि प्राप्नोति, ह्रस्वः इति सूत्रेण अभ्यासस्य ह्रस्वः भवति। एवमेव तेन ह्रस्वे कृते सति या अतुस् या उस् इत्यवस्थायाम् अत्र आतो लोप इति सूत्रेण आकारस्य लोपे ययतुः ययुः तस्ततुः तस्तु इति प्रयोगौ एतौ सिद्ध्यतः। तुकः अवकाशः अग्निचित् सोमसुत् इत्येव। अत्र अपच्छतुः अपच्छुः इत्यत्र उभयोः प्राप्नोति स्थितिः भवति। अर्थात् अत्र अपचच्छतुः अपचच्छुः इत्यत्र अत्र ह्रस्वस्यापि प्राप्तिः वर्तते, तुगागमस्यापि प्राप्तिः वर्तते। कथमिति चेत् वयम् अत्र विचारयामः। अपि इति उपसर्गः, छो इति धातुः वर्तते। तो छो धातोः यदा अत्र लिट् लकारः भवति, अप छो लिट्, अत्रापि प्रथमा द्विवचने तस् प्रत्ययः, बहुवचने झि प्रत्ययः, तत्र तयोः स्थाने क्रमशः अतुस् उस् इति आदेशो भवतः। तेन अप छो अतुस् अप छो उस् इति अवस्था भवति। अत्र आदेश उपदेशस्य आत्वे द्वित्वे कृते सति अप छ छा नहीं क्षमता अप छा छा अतुस् अप छा छा उस् इति जायते। अत्र ह्रस्व सूत्रेण ह्रस्वस्य प्राप्तिः, अथ च अभ्यासे चर्च इति सूत्रेण चर्त विधानस्य प्राप्तिः भवति। अत्र यदा ह्रस्वः भवति एवमेव ह्रस्वे कृते
अत्र तुगागमस्य प्राप्तिर्भवति छेच इति सूत्रं वर्तते। तो छेच इति सूत्रं छे परे अत्र तुगागमः भवति। अत्र उभयं प्राप्नोति। छेच इति सूत्रेण तुगागमस्य प्राप्तिः वर्तते, अथ च ह्रस्व इति सूत्रेण ह्रस्वस्य प्राप्तिः वर्तते। अत्र किं स्यात् चेत् अत्र ह्रस्वः पूर्वं क्रियते, अत्र द्विवचने कृते। अत्र यदा अलोपः भवति या तो लोपिठ चित्तेन तेन आकारस्य लोपः भवति। अपच्छतु इत्यत्र अपचच्छतु इत्यत्र यः आकारः वर्तते तस्य आत्मस्य लोपः भवति अत्र। एवं ह्रस्वमपि अत्र भवति। तत्र ह्रस्वविषये अभ्यास ह्रस्वविषये अत्र कार्यं वर्तते। अभ्यासस्य अत्र ह्रस्वः भवति। ह्रस्वे कृते सति यदि किं स्यात् अत्र किं भवति, अत्र तुगागमः अपि प्राप्नुयात्। अत्र ह्रस्वस्य अवकाशः हेतु तुगागमस्य अत्र वर्तते, ये उभयस्य प्राप्तिः अत्र वर्तते। अर्थात् अत्र किं भवति, स्थानिवत्वात् अत्र द्विवचने कृते छ छ इति स्थिते दीर्घात् इति अत्र तुगागमस्य प्राप्तिः भवति। किन्तु अत्र अजन्तत्वाभावात् अत्र ह्रस्वः न स्यात्। किं कारणं वर्तते, यद्यपि अत्र छेच इति सूत्रेण तु न भवति तुगागमः, प्राप्तिर्नास्ति, किन्तु दीर्घात् इति सूत्रं वर्तते। दीर्घात् छे परे वैकल्पिकः तुगागमः भवति, तेन अत्र तुगागमस्य प्राप्तिः भवति। तुगागमे कृते तुकः तत्र व्यवधानात् छ परत्वाभावात् अत्र ह्रस्वः न स्यात् इति कृत्वा अत्र तादृशः विचारः वर्तते। एवं अपचच्छतुः अपच्छुः इत्यत्र दोषः अत्र दत्तः वर्तते। एवमेव अग्रेपि तावत् विचारः भवति। कीदृशः विचारः तावत् वयं तत्र कथयामः। अत्र अग्रे तावत् वर्तते, अत्र इत्वस्य अवकाशः नहीं एवं तत्र अत्वस्य अवकाशः, अत्वविषये अत्वस्य अवकाशः चक्रतु चक्रु अभ्यास अत्व यथा क्री धातु यत्रापि लिट् लकारः प्रथम पुरुषस्य द्विवचने तस्, बहुवचने झी, तस्य स्थाने क्रमशः तस् उस अतुस् उस इति आदेशे क्री अतुस् क्री उस इत्यवस्थायां द्वित्वाधिकार्ये सति अत्र क्री क्री अतुसि क्री क्री उस इति भवति। अत्र उरत् इति अत्वे पूर्णपरः इति रपरे कर क्री इत्यवस्थायाम् अभ्यास तत्र हलादिशेषे क क्री इति अत्र कुहुश्चु इत्यत्र चवर्गादेशे अत्र चक्रतुः इति रूपं भवति, चक्र इति रूपं भवति। तो अत्र अकारस्य अभ्यासस्य अत्वं भवति उरत् इति सूत्रेण यथा पूर्वमस्माभिः उक्तं। तस्य अत्वस्य अवकाशः सः वर्तते, तस्य कश्चन बाधकः नास्ति। एवं तुकः अवकाशः तत्र अग्निचित् सोमसुत् इत्यत्र वर्तते एव, यच्च पूर्वं दर्शितम्। अत्र अपचच्छ्रिदतुः अपचच्छ्रिदुः अत्र दोषः। अत्र अपपूर्वक अत्र छ्रिद धातुः वर्तते, छ्रिद इति। अयं छ्रिद धातुः
यः वर्तते यस्य रूपं तावत् छर्दति छर्दतः छर्दन्ति इत्यादि रूपेण तस्य स्वरूपं गच्छति। अत्र छ्रिद धातोः अत्र लिट् लकारे एव स्वरूपम् अस्ति। अप छ्रिद अतुस् अप छ्रिद उस् इत्यवस्थायाम् अत्र किं भवति, तत्र अत्र अभ्यासादिकार्य अर्थात द्वित्वे सति अप एवं अभ्यास तत्र अप श्री श्रीद अप श्री श्रीद उस इत्यवस्था जायते। अस्याम् अवस्थायां किं भवति, अत्र अभ्यास संज्ञा तु भवत्येव। अत्रापि उरत इति अत्वे चर्त्वे च कृते सति अत्र च छ्रिद अप च छ्रिद अप च छ्रिद अप च छ्रिद उस अप च छ्रिद उस इत्यवस्था जायते। एतस्याम् अवस्थायामेव अत्र विचारः प्रवर्तते। कीदृशः विचारः इति तावत् उच्यते। अत्र अस्याम् अवस्थायाम् अत्र तुगागमस्य प्राप्तिः भवति, उरत अत्वस्य प्राप्तिः भवति। अत्र तुगागम विधायकं शास्त्रं वर्तते, छेच इति शास्त्रम्। अथ च अत्र अत्वविधायकं शास्त्रं तदेव वर्तते, अर्थात उरत इति सूत्रमेव वर्तते। अत्र उभयोः प्राप्तिर्भवति, किन्तु अत्र तुगागमं प्रबाध्य अत्र ह्रस्वे सति तत्र अत्वे सति अत्र कार्यं भवति। यतोहि अत्र तुगागमः चेत् स्यात् तर्हि किं भवेत्, यतोहि अत्र यद्यपि अत्र तस्य प्राप्तिः वर्तते एवमेव तत्र तुगागमस्य प्राप्तिः वर्तते। अत्र यदि पूर्वं तुक् स्यात् ततः ऋकारान्तत्वाभावात् उरत इति अत्वं न स्यात्। कथमिति, यतोहि यः तुक् भवति तत् ह्रस्वस्यैव तुगागमः भवति, तर्हि अत्र ऋकारान्तं तत्र न स्यात्, तेन उरतः अत्वमत्र न स्यात्। एतदर्थम् अत्र तुगागम प्रबाद्य अत्र ह्रस्वे सति अनन्तरं तत्र छेच इति सूत्रेण तुगागमे कृते सति अपचच्छ्रिदतुः अपचच्छ्रिदुः इति रूपं जायते। एवं स्वरूपं तस्य भवति। एवं इत्वस्य विषये अपि तत्र चिन्तनीयम्। यथा ईयक्षति पिपक्षति इति उदाहरणं वर्तते, अत्र इत्वं तत्र चरितार्थं वर्तते। अत्र किमस्ति स्वरूपं, तो अत्र यज धातुः पच धातुः पक्तुमिच्छति यष्टुमिच्छति इति विग्रहे अत्र सनि सति अत्र यज यज ययज स पच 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 सा इति भवति। अत्र किं भवति, अत्र यः यज इत्यत्र यः चकारः वर्तते, जकारः वर्तते, ययज इत्यत्र यः चकार जकारः, पपच इत्यत्र चकारः, अत्र किं भवति तस्य, अत्र कुत्वे सकारस्य षत्वे काखश क्ष इति कृते सति तत्र य यक्ष प पक्ष इति भवति। सन्यतः इत्युक्ते यक्ष
पिपक्ष इति भवति। अत्र यक्ष इत्यस्मात् लटि सति यक्षति, एवमेव विपक्ष इत्यस्मात् लटि सति पिपक्षति इति रूपं जायते। अत्र एवमेव अत्रापि स्थितिः वर्तते। अत्र इत्त्वम् अत्र सम्यक्तया चरितार्थं न तत्र कश्चन दोषः। तो एवम् इत्त्वस्य अवकाशः अयं प्रयोगः भवति। एवमेव तुकः अवकाशः अग्निचित् सोमसुत् इति भवति। इह उभयं प्राप्नोति, चिच्छादयति चिच्छर्दयति। कथमिति अत्र ण्यन्त छित धातुः वर्तते, छत धातु, क्षमतां क्षद धातुः, अत्र छदिर् इति धातुः वर्तते, छर्द धातुः अत्र छिद तत्र एवं चिच्छाद इति तत्र छादि धातु छर धातु धातुद्वयम् अत्र कल्पनीयमस्ति। अत्र छद धातु इत्यस्य तत्र छादयति छादि, एवं छर्द धातु इत्यस्य छर्दयति इति रूपं चलति। अत्र उभयत्र सन् प्रत्ययः तेन चिच्छादयीषति चिच्छर्दयीषति इति रूपं भवति। अर्थात् ण्यन्ताच्छादि धातोः ण्यन्ताच्छर्दि धातोः अत्र सनि सति एतत् रूपं विद्यते। अत्र किमस्ति, यदा अत्र सनि सति द्वित्वादिकार्यं भवति तदा अत्र किमस्ति, अत्र छादिस छर्दिस इत्यवस्था वर्तते। अत्र सन्यता इति इत्त्वस्यापि प्राप्तिः वर्तते। अथ च अत्र छेच इति सूत्रेण तुगागमस्यापि प्राप्तिः वर्तते। अत्र किं स्यात् इति प्रश्नः जागर्ति। तो अत्र किं भवति, अत्र तुकं परत्वात् प्रवाद्य अत्र सन्नतः इति ते सति चिच्छादयीषति चिच्छर्दयीषति इति रूपं भवति। चेत् अत्र तुगागमः स्यात् तर्हि किं भवेत् इति प्रश्नः वर्तते। यतोहि यदा अत्र तुगागमः स्यात् तर्हि अत्र ह्रस्वात् अत्र किं भवति, अत्र एतेषु स्थलेषु अत्र यदा तत्र यः अत्र सन्यतः इति रूपं वर्तते तत् तुगागमस्य मध्ये व्यवधानस्य सत्वात् अत्र इत्त्व विधानं न भवितुमर्हेत् इति कृत्वा अत्र तुकं प्रवाद्य पूर्वम् इत्त्वम् अनन्तरम् अत्र तुगागमे सति चिच्छादयीषति चिच्छर्दयीषति इति रूपं जायते। एवम् अत्र गुणविषये चिन्तनं वर्तते। गुणस्य अवकाशः लो लीयते वे विद्यते। अत्र लूञ् छेदने धातु भिदिर्द्वैधीकरणे इति धातुः। अत्र यङ् इषति, अत्र लू लूय भीद या इति एवं रूपं वर्तते। अत्र किं भवति, यङ् लुकि यङि यदा यङ् भवति द्वित्वादिकार्यं जायते तस्मिन् एव समये अत्र गुणो यङ् लुकि इति सूत्रं वर्तते। गुणो यङ् लुकि इति सूत्रेण यङ् यङ् लुकि च एवं भवति। तथा यङ् लुकि परे यङि परे च अभ्यासस्य गुणः भवति। अतएव सूत्रस्य तत्र वृत्तिः तत्र दत्ता वर्तते। गुणो यङ् लुकोः अभ्यासस्य गुणः स्यात् यङ् यङ् लुकि च। तो एवम् अत्र गुणः अपि प्राप्नोति, गुणस्य अवकाशः अत्र भवति। अत्र गुणः चरितार्थः वर्तते, लो लूयते वे विद्यते। तुगागमस्य अवकाशः अग्निचित् सोमसुत् इत्येव वर्तते। अत्र चेच्छिद्यते छुष्यते क्षुप्यते। अत्र
उभयस्य प्राप्तिर्भवति, तुगागमस्य प्राप्तिर्भवति, दीर्घस्यापि प्राप्तिर्भवति। अत्र क्षुप धातुः वर्तते अथवा छिद धातुः वर्तते। अत्रापि यङ् प्रत्ययः, यङ् सति अत्र द्वित्वे अभ्यासे सति अत्र ची छिद य चु छुप य इति भवति। अत्र गुणः प्राप्नोति, गुणो यङ् इति सूत्रेण, अथ च अत्र छेच इति सूत्रेण अत्र तुगागमः प्राप्नोति, उभयोः प्राप्तिर्भवति। अत्र तुगागमं प्रबाध्य अत्र गुणे सति चेच्छिद्यते चोच्छुप्यते इति चोच्छुप्यते इति भवति। अत्रापि चेत् तुगागमः स्यात् तर्हि मध्ये व्यवधानस्य सत्त्वात् अत्र न स्यात् अभ्यासस्य गुणः, एतदर्थम् अत्र एतत् सर्वं वर्तते। तो इत्थम् एतस्मिन् विषये भूयान् विचारः अत्र वर्तते। एतद्विषये अत्र एकः विचारः अत्र समागतः भाष्य तत्र प्रदीप उद्योतयोः मध्ये। तत्र कश्चन विचारः अस्माभिः करणीयः। तत्र विषयः वर्तते अपचच्छतुः इति विषये। कीदृशः विचारः आगतः उच्यते तावत्। अत्र यदा अपूर्वक तत्र छो-छेदने इति धातुः वर्तते, अत्र अतुष तुष तस् प्रत्यय तस्य स्थाने अतुषि इति आदेशः यदा द्वित्यादिकार्यं भवति आत्मं च भवति तदा च तत्र छ अतुस् इति जायते। अत्र आतोलोपे आकारलोपः भवति। आकारलोपे सति तस्य छ इति रूपाभावात् अत्र द्वित्वं कथं स्यात् तस्य विषये कैयटेन समाहितं यत् तस्य स्थानिवद्भावात् तत्र दुर्वचनं भवति, तेन छ इति स्थितिर्जायते। अत्र दीर्घात् इति पूर्वं तुक् स्यात् तदा अजन्तत्वाभावात् अतः ह्रस्वः न स्यात् इति कृत्वा अत्र तुगं प्रबाध्य अत्र ह्रस्वः भवति इति समाहितवान्। एतद्विषये अत्र नागेशः कथयति अत्र द्विर्वचनेचि इति सूत्रेण अत्र द्वित्वनिषेधस्य सत्त्वात् अने तत्र द्विर्वचने इति तत्र अजादेशस्य निषेधः भवितुमर्हति द्विर्वचनेचि इत्यनेन एवं रूपेण अत्र कथितम्। अर्थात् अनेन रूपातिदेशः भवति इत्यर्थः। तो अचः परस्मैनिति अत्र न प्रवर्तते पूर्वत्वेन दृष्टस्य कार्यत्वाभावात्, अतः स्थानिभावः अस्थानिदादेशो नल्विधौ इति सूत्रेण एव भवति। दुर्वचन विषये तत्र तस्य निषेधः न भवति। अत्र च अचः परस्मिन् पूर्वविधौ इति सूत्रस्य अत्र प्रवृत्तिर्न जायते यतो स्थानीभूतात् पूर्वत्वेन दृष्टस्य विधेः अभावात् एवम् अत्र चिन्तितवान्। एवमेव तत्र ह्रस्वो न इति यत् उक्तं वर्तते तत्रैव तस्य विषये अत्र नागेशः कथयति ह्रस्वश्रुत्या अच् परिभाषोपस्थितेः। ह्रस्वश्रुत्या अच् परिभाषोपस्थित्यस्य किं तात्पर्यम् अचः इति यत् ह्रस्व दीर्घ प्लुत शब्दैः ह्रस्व दीर्घ प्लुताः विधीयन्ते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते इति तत्र कथितं वर्तते। तद्विषये इति एतत् उक्तं वर्तते। पूर्वं तु ह्रस्वे छेच इति तुक् सति रूपसिद्धि इति भावः हलादिशेषस्तु न अभ्यास संज्ञा प्रवृत्ति काले साक्षात् स्थानिद्वारा वा सन्निहितानामेव हलां तेन निवृत्ते सत्त्वात्। अत्र च नुगतः इति नुग् विधानं ज्ञापकम् इति एव रूपेण तस्य विषये व्याख्यानम् अत्र कृतवान् भाष्यकारः तत्र नागेशः क्षम्यताम्। अग्रे तावत् वार्तिकं भवति यणादेशादाद् गुणः। यणादेशात् आद् गुणः भवति विप्रतिषेधेन।
अर्थात यत्र आद्गुणः इति सूत्रस्य यणादेशस्य उभयोः प्राप्तिः तत्र आद्गुणः विप्रतिषेधेन भवति। यदा अत्र यणादेशस्य अवकाशः भवति तद्यत्र मद्भत्र इत्यत्र, एवमेव आद्गुणस्य अवकाशः भवति खट्वेन्द्रः खट्टोदकम् इत्यत्र। अत्र उभयत्र उह्य उभयं प्राप्नोति, वृक्षोत्र प्लक्षोत्र। कथम उभयं प्राप्नोति? अत्र वृक्षस्स अत्र प्लक्षस्स अत्र इत्यवस्था वर्तते। अत्र सकारस्य स्थाने अत्र सजुषोर् इति रु सति अत्र अतोरोरप्लुतादप्लुते इति सूत्रेण तत्र उत्तो विशिष्टस्य उदित उकारि संज्ञा विशिष्टस्य रेफस्य स्थाने अत्र उकारे वृक्ष उ अत्र प्लक्ष उ अत्र इत्यवस्था भवति। अत्र आद्गुणः इत्यनेन गुणः अपि प्राप्तिः वर्तते, ईगो यणि सूत्रेण यणः अपि प्राप्तिः वर्तते। कस्य विधानं स्यात्? अतः अत्र किं भवति? अत्र परत्वात् अत्र विप्रतिषेधेन यणादेशं प्रबाध्य अत्र गुणः प्रवर्तते। तेन गुणे एङ्गः पदान्तादि पूर्वरूपे कृते सति वृक्षोत्र प्लक्षोत्र एवं भूतानां रूपाणां सिद्धिर्भवति। एवं भूतः महान् विचारः अत्र वर्तते। अग्रेपि एतस्मिन् सूत्रे भूयान् विचारः वर्तते, तस्य विषये अनन्तरं वयं चिन्तयामः। अद्य अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।